ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्।
ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्।
ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्।
ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्।
ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शं शनैश्चराय नमः। कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्।
ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्
ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात् ॐ शं शनैश्चराय नमः कालदेवाय धीमहि तन्नः मन्दः प्रचोदयात्।